नमो गणाधिपाय ते त्वया जगद्विनिर्मितं निजेच्छया च पाल्यते धुनावशे तव स्थितं त्वमन्तरात्मकोऽस्य मुष्य तन्मयि स्थितः पुनीः मां जगत्पतेऽम्बिका तनूज नित्यशाङ्करे गणेश्वरः कृपानिधिर्जगत्पतिः परात्परः प्रभुः स्वलीलया भवच्छिवान्मदावलाननः गिरीन्द्रजातनुभवस्तमेव सर्वकर्मसु प्रपूजयन्ति देहिनः समाप्नुवन्ति चेप्सितम् चतुष्पुमर्थदायिभिश्चतुष्करैर्विलम्बिना सहोदरेण सोदरेण पद्मजाण्डसन्ततेः पदद्वयेन चापदां निवारकेण भासुरं भजे भवात्मजं प्रभुं प्रसन्नवक्त्रमद्वयम् बलिष्ठमूषिकाधिराज पृष्ठनिष्ठविष्ठर प्रतिष्ठितं गणप्रबर्ह पारमेष्ठ्यशोभितं गरिष्ठमात्मभक्तकार्य विघ्नवर्गभञ्जने पटिष्ठमाश्रितावने भजामि विघ्ननायकं भजामि शूर्पकर्णमग्रजं गृहस्य शङ्करात्मजं गजाननं समस्तदेववृन्दवन्दितम् महान्तराय शान्तिदं मतिप्रदं मनीषिणां गतिं श्रुतिस्मृतिस्तुतं गणेश्वरं मदीश्वरम् यदङ्घ्रिपल्लवस्मृतिर्निरन्तराय सिद्धिदा यमेव बुद्धिशालिनः स्मरन्त्यहर्निशं हृदि यमाश्रितस्तरत्यलङ्घ्य कालकर्मबन्धनम् त्वमेव चित्सुखात्मकं भजामि विघ्ननायकम् कराम्बुजैः स्फुरद्वराभयाक्षसूत्रपुस्तकम् शृणिंसबीजपूरकाब्जपाशदन्तमोदकान् वहन् किरीटकुण्डलादि दिव्यभूषणोज्ज्वलो गजाननो गणाधिपः प्रभुर्जयत्यहर्निशम् गिरीन्द्रजामहेशयोः परस्परानुरागजम् निजानुभूतचित्सुखं सुरैरुपास्य दैवतम् गणेश्वरं गुरुं गुहस्य विघ्नवर्गघातिनं गजाननं भजाम्यहं न दैवमन्यमाश्रये गणेशपञ्चचामरस्तुतिं पठध्वमादरात् मनीषितार्थदायकं मनीषिणः कलौ युगे निरन्तराय सिद्धिदं चिरन्तनोक्तिसम्मतं निरन्तरं गणेशभक्ति शुद्धचित्तवृत्तयः इति श्रीसुब्रह्मण्ययोगी विरचिता श्रीगणेशपञ्चचामरस्तुतिः।